दक्षिणामूर्तये नमः। श्रीपार्वत्युवाच देवदेव जगन्नाथ विश्वमूर्तिपरात्पर नमस्तेऽस्तु त्रयीनाथ परमानन्दकारक कवचं दक्षिणामूर्तेः कृपया वद मे प्रभो। ईश्वर उवाच वक्ष्येऽहं देवदेवेशी दक्षिणामूर्तिमव्ययं कवचं सर्वपापघ्नं वेदान्तं ज्ञानगोचरम् अणिमादिमहासिद्धि विधानाचतुरं शुभं वेदशास्त्रपुराणानि कवितार्क एव च बहुधा देवि जायन्ते कवचस्य प्रभावतः ऋषिर्ब्रह्मा समुद्दिष्टः छन्दोनुष्टुबुधाहृतं देवता दक्षिणामूर्ति परमात्मा सदाशिवः बीजं वेदादिकं चैव स्वाहा शक्तिबुधाहृता सर्वज्ञात्वेऽपि देवेशी विनियोगः प्रचक्षते ध्याये ततो महादेवं दक्षिणामूर्तिमीश्वरं शुद्धस्फटिकसंकाशं जटामण्डलमण्डितम् अद्वन्द्वं नेत्रम् अमलेन्दुकमलावतंसं हंसावलम्बितसमानजटाकलापम् आनीलकण्ठ उपकण्ठमुनिप्रवीरम् अध्यापयन्तम् अवलोकय लोकनाथम्। ॐ शिरो मे दक्षिणामूर्ति अव्यात्पालं महेश्वरः दृशौ पातु महादेवः श्रवणे चन्द्रशेखरः कपोलौ पातु मे रुद्रः नासां पातु जगद्गुरुः मुखं गौरीपतिं पातु रसनां वेदरूपधृत् दशनां त्रिपुरध्वंसी च वोष्ठं पन्नगभूषणः अधरं पातु विश्वात्मा हनु पातु जगन्मयः चुबुकं देवदेवस्तु पातु कण्ठं जटाधरः स्कन्धो मे पातु शुद्धात्मा करो पातु यमान्तकः कुचाग्रं करमध्यं च नखरान् शङ्करस्वयं हृन्मे पशुपतिं पातु पार्श्वे परमपुरुषः मध्यमं पातु सर्वो मे नाभिं नारायणप्रियः कटिं पातु जगद्भक्ता स्तकिनी च मृडस्वयं कृत्तिवासा स्वयं गुह्यम् ऊरु पातु पिनाकधृत् जाननी त्र्यम्बकः पातु जङ्गे पातु सदाशिवः स्मराहि पातु मे पादौ पातु सर्वाङ्गमीश्वरः इतीदं कवचं देवी परमानन्ददायकं ज्ञानवागर्ददं वीर्यम् अणिमादिविभूतिदम् आयुरारोग्यमैश्वर्यम् अपमृत्युभयापहं प्रातःकाले शुचिर्भूत्वा त्रिवारं सर्वदा जपेत् नित्यं पूजासमायुक्त संवत्सरमतन्द्रितः जपेत् त्रिसन्ध्ययोर्विद्यान् वेदशास्त्रार्थपारङ्गः गज्जपज्जैस्तदा चापि नाटका स्वयमेव हि निर्गच्छन्ति मुखाम्भोजात् स च मे तन्न संशयः। ॐ शान्ति शान्ति शान्तिः।